अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयं प्रवाला। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपवस्ये हठतोपलभ्यते नान्तो न चादेन च सम्पतिष्ठा। अश्वत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण चेत्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता नानिवर्तन्ते भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहहितसङ्गदोषा अध्यात्मनित्या विनिवृत्तिकामः। द्वन्द्वेन मुक्तः सुखदुःखसंज्ञे गच्छन्दमूढः पदमाव्ययं च। न तदभासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धमा परमं मम। ममेवांशो जीवलोके जीवभूतः सनातनः। मनःष्ठानि षष्ठानि भूतानि इन्द्रियाणि प्रकृतिस्थानि पश्यति। शरीरं यदवाप्नोति तच्चाप्युक्तात्मतीश्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधीशाय मनश्चायं विषयानुपसेवते। उक्रामन्तं विस्मृतं वापि भुञ्जानं वा गुणान्वितं। विमूढायानुपश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मनवस्थितं। यतन्तो प्राकृतात्मानो नैनं पश्यन्त चेतसः। यदादित्यगतं तेजो जगद्भासयतेऽखिलं। यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धिमामकं। गामाविश्य च भूतानि धारयाम्यहं ओजसा। पुष्णामि चौषधिः सर्वा सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं। सर्वस्य चाहं हृदि सन्निविष्टो अतः स्मृते ज्ञानमपोहनं च। वेदेश सर्वैरहमेव विद्यो वेदान्तकृद्वेदविदेव चाहं। द्वामिमो पुरुषो लोके क्षरः साक्षर एव च। क्षरः सर्वाणि भूतानि स्फुटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः। यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः। यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेवं सम्मूढो जानाति पुरुषोत्तमं। स सर्वविद भजति मां
सर्वभावेन भारत इति गुह्यतमं शास्त्रम् मिदमुक्तं मिदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत भारत ओम ॐ तत्सदिति श्रीमद्भगवद्गीता ॐ सुपनिषत्सु सुपनिषत्सु ब्रह्मविद्याया योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम 15 अध्याय। हे मेरे नाथ, मैं आपको बोलूँ